श्रीमद्भागवत महापुराणं कैंटो 1 अध्यायम् 8 श्लोकास् 51 to 58। तत्राहामर्षितो भीमः तस्य श्रेयान्वधः स्मृतः न भर्तुर्नात्मनश्चार्थे यो अहन् सुप्तान् शिशून् वृथा। निशम्य भीमगदितं द्रौपद्याश्च चतुर्भुजः आलोक्य वदनं सख्युः इदमाह हसन्निव। श्रीकृष्ण उवाच ब्रह्मबन्धुर्न हन्तव्या आततायैव दार्हणः मयैवोभयमाम्नातं परिपाह्यनुशासनम्। कुरु प्रतिश्रुतं सत्यं यत्तत् सान्त्वयता प्रियां प्रियञ्च भीमसेनस्य पाञ्चाल्या मह्यमेव च। सूत उवाच अर्जुनः सहसाज्ञाय हरेर्हर्दम् अथासिना मणिं जहारमूर्धन्यं द्विजस्य सह मूर्धजम् विमुच्य रशनाबद्धं बालहत्याहतप्रभं तेजसा मणिना हीनं शिबिरान्निरयापयत्। वपनं द्रविणादानं स्थानान्निर्यापणं तथा एष हि ब्रह्मबन्धूनां वधो नान्योऽस्ति दैहिकः। पुत्रशोकातुराः सर्वे पाण्डवाः सह कृष्णया स्वानां मृतानां यत्कृत्यं चक्रुर्निर्हरणादिकम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे द्रौणिनिग्रहो नाम सप्तमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।